हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्राभिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपवये श्रीर्मादेवीर्जुषतां कांसोस्मितां हिरण्यप्राकारां मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्याः लक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुराश्रयेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां अलक्ष्मीं नाशयाम्यहम् अभोदिमसमृद्धिं च सर्वान्निर्णुद मे गृहा गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्णी ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भवकर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपस्रजन्तु स्निग्धानि चिक्ली तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां यः करिणीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं यः शुचिप्रयतो भूत्वा जुहुयादा च मन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपे पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भषसि पद्माक्षी
येन सौख्यं लभाम्यहम्। अश्वदायै गोदायै धनदायै महाधने, धनं मे लभतां देवी सर्वकामांश्च देहि मे। पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी, विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्त्वम्। पुत्रपौत्रं धनं धान्यं हस्तश्वादिगवेरथम्, प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनं अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः, धनं इन्द्रो बृहस्पतिर्वरुणं धनमस्तु मे। वैनतेय सोमं पिब सोमं पिबतु वृत्रः, सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः, भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपे। सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे, भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां, लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभा। महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदया। आनन्दः कर्दमश्रितश्चिक्लीत इति विश्रुतः, ऋषयश्च श्रियः पुत्रा महिषेर्देवि देवता। ऋणरोगादिदारिद्र्यं पापश्च अपमृत्यवः, भयशोकमनस्तापा नश्यन्तु मम सर्वदा। श्रीवर्चस्वमायुष्यमारोग्यम् अविधाक्षोभमानं महीयते। धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। ॐ शान्ति शान्ति शान्ति।